श्री सरस्वती वन्दना। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सरस्वती मया दृष्टा वीणा पुस्तकधारिणी। हंसवाहन संयुक्ता विद्यादानं करोतु मे। प्रथमं भारती नाम द्वितीयं च सरस्वती। तृतीयं शारदा देवी चतुर्थं हंसवाहिनी। पञ्चमं तु जगन्माता षष्ठं वागीश्वरी तथा। सप्तमं चैव कौमारी अष्टमं वरदायिनी। नवमं बुद्धिदात्री च दशमं ब्रह्मचारिणी। एकादशं चन्द्रघण्टा द्वादशं भुवनेश्वरी। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। जिह्वाग्रे वसते तस्य ब्रह्मरूपा सरस्वती। ब्रह्मरूपा सरस्वती। श्री सरस्वत्यै नमः।